श्रीवेङ्कटेश्वरप्रपत्ति। ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतसर्वलोक सर्वज्ञसक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजाता श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। आनूपुरार्चितसुजातसुगन्धिपुष्प सौरभ्यसौरभखरौ समसन्निवेशौ सौम्यौ सदानुभनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सद्यो विकासिसमुदित्वरसान्द्ररागा सौरभ्यनिर्भरसरोरुह सौम्यवार्तां सम्यक्षुसाहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वजसुधाखलसातपत्रा वज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मराघौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांसुबिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममादधानौ कान्तानवाङ्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमहीतदनुरूपनिजानुभावा नीकादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्यानमद्भिदि शिवादिकिरीटकोटि प्रत्युप्तदीप्तनवरत्नमःप्ररोहै नीराजनाविधिमुदारमुपादधानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोपदे परमित्युदितप्रशंसौ यौ मध्ववुत्स इति भोग्यतयाप्युपात्तौ भूयस्तथेति तव पाणितलप्रदिष्टौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पार्थाय तत्शत्रुससारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिह तौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मन्मूर्ध्निकाळीयफने विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अम्लानहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ
आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायः प्रपन्नजनता प्रथमावगाह्यौ मातुस्तनाविवसिसोरमृतायमाणौ प्राप्तौ परस्परतुलामतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्त्वोत्तरैः सततसेव्यपदाम्बुजेन संसारतारकदयार्द्रदृगं चलेन सौम्योपयन्तृमुनिना मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीसश्रिया घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेयतया स्फुरन्त्या नित्याश्रिताय निरवत्यगुणाय तुभ्यं स्यां किं करो वृषगिरीश न जातु मह्यम्। इति श्रीवेङ्कटेशप्रपत्तिः सम्पूर्णम्।